व्याख्या मुद्रां करसरसजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरै पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंसिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। तत्प्रादौ अत्र गोत्रे लुगच् इति सूत्रस्य व्याख्यानं प्रवर्तते। तत्रैव गोत्रे लुगच् इत्यस्य व्याख्यान विषये एकवचन द्विवचनान्तस्य प्रवृत्तो बहुषु लोपो यूनि इति यद्वार्तिकं वर्तते तस्य व्याख्यानं जातमासीत्। अद्य तत्र विचारः भवति गर्ग भार्गविका ग्रहणं वा नियमार्थम्। अत्र एकं सूत्रम् अग्रे भविष्यति। यः बहुत्वविवक्षायाम् अपत्यप्रत्ययस्य लोपं विदधाति। तत्सूत्रमस्ति तावत् अत्रिभृगु कुत्स वसिष्ठ गौतमांगिरसोभ्यश्च इति सूत्रं वर्तते, यस्य अर्थः अस्ति अत्र अत्रि प्रभृतिभ्यः विहितस्य गोत्रप्रत्ययस्य लुग् भवति तत्कृते बहुत्वे न तु स्त्रियाम् इति सूत्रार्थः वर्तते। तो अत्र यदा गोत्रे लुगच् इति सूत्रेणैव लोपः भवति तर्हि अत्रि भृगु कुत्स इत्यादि सूत्रे एतेषां ग्रहणं कथं वर्तते। इतः पूर्वं तत् सूत्रं वर्तते यः बहुत्व व्यवस्थायाम् अत्र गोत्रप्रत्ययस्यैव गर्गादिभ्यः विहितः यः गोत्रप्रत्ययः गर्गादिभ्यो इति सूत्रेण भवति तस्य अपि बहुत्वावस्थायां ययोश्च इति सूत्रेण लोपः भवति। तेन गर्गाः वत्साः विदाः एवं रूपेण तत्र प्रयोगाः साधिताः सन्ति। एतत्सूत्रद्वयमादाय अयं विचारः प्रवर्तते। गार्गभारविका ग्रहणं वा नियमार्थम् अथवा गर्गभारविका ग्रहणं नियमार्थं भविष्यति। एतस्य गोत्प्रत्यान्तस्य द्वितीयम् अर्थम् उपसंक्रान्तस्य लुग् भवति नान्यस्य। तत्र कीदृशः नियमः तत्र जायते। भाष्यकारः कथयति एतस्यैव गोत्रप्रत्ययान्तस्य द्वितीयम् अर्थम् उपसंक्रान्तस्य अलुग् भवति, अन्यस्य न अलुग् भवति। बहुते तो लुग् भवति किन्तु अन्यत्र यत्र सूत्रे गार्गभारिका ग्रहणं वर्तते तेन अत्र नियमार्थम् अत्र भवति
कथं भूतानियमः एतस्य गोत्र प्रत्यान्तस्य द्वितीयम् अर्थं संक्रान्तस्य अलुग् भवति, अन्यस्य अलुग् न भवति, यथा सर्वत्र लुग् भवति। यतो हि गोत्रे अलुगच् इति सूत्रं यद् वर्तते तत्र तस्य अर्थः एव तादृशः कृतः वर्तते। तद् गोत्रप्रत्यान्तस्य अजादौ प्रत्यये परे तत्र अलुग् भवति। एवं रूपेण अत्र पूर्वं प्रतिपादितमासीत्। अधुना अत्र गर्गभाविकाग्रहणं यद् वर्तते तेन तन्नियमार्थं भवति यत् गोत्रप्रत्यान्तस्य एतस्य गोत्रप्रत्यान्तस्य तय्यवृतसङ्कृतान्तस्य अलुग् भवति, अन्यस्य अलुग् न भवति इत्यर्थः। अग्रे तावत् उच्यते यदपि उच्यते एकवचनात् द्विवचनात् अन्तस्य च प्रवृत्तौ बहुषु लोपः यूनि वक्तव्यः। एकवचनात् द्विवचनान्तस्य च प्रवृत्तौ, यदा एकवचनान्तस्य प्रवृत्तिर्भवति द्विवचनान्तस्य वा प्रवृत्तिर्भवति, तो एकवचनान्तस्य द्विवचनान्तस्य च प्रवृत्तौ बहुषु लोपः भवति। कदा यूनि बहुषु लोपः तद् बहुतवीक्षायां तत्र यूनि अर्थात् युवापत्ये लोपः वक्तव्यः। अययो बहुषु इययो बहुषु अर्थात अय प्रत्ययान्तः यदा तत्र बहुत्वं विवक्षं भवति तर्हि अय प्रत्ययस्य लोपः भवति। एवं बहुत्वविवक्षं यदा यय प्रत्ययः तस्य लोपः भवति। ययोस् इति सूत्रं वर्तते, तत्सूत्रं तत्र लोपो अनयोः प्रत्यययोः युवापत्यार्थे तत्र लोपं विदधाति इत्यर्थः। इति एवं रूपेण अत्र कथयति अययो बहुषु इत्युच्यमानः लुङ् अत्र न प्राप्नोति, अर्थात् तत्र एकवचनात् एकवचन विषये द्विवचन विषये न प्राप्नोति। अग्रे तावत् विचारयति मा भूदेवम् अययो बहुषु ययो बहुषु इति अयन्तं यद् बहुषु ययन्तं यद् बहुषु इत्येवं भविष्यति। अर्थात् अत्र अययो बहुषु ययो बहुषु अर्थात बहुद्वीक्षां यत् अत्र अय प्रत्ययः बहुद्वीक्षां यत्र यय प्रत्ययः एवं अर्थः न करणीयः, अपितु अय प्रत्ययान्तः यदा बहुत्वविवक्षायां भवति यय प्रत्ययान्तः यदा बहुत्वविवक्षायां भवति तदा ययोस् इति सूत्रेण अनयोः प्रत्यययोः लोपः भवति। एवं रूपेण अत्र दोषः करणीयः। ननु चोक्तं नैवं शक्यं इह दोषः स्यात् काश्यप प्रकृतिकृतिकायाः काश्यपाः अद्यदा अयन्तं यद् बहुषु यन्तं यद् बहुषु इत्येवम् अर्थः क्रियते तदा काश्यप प्रकृतिकृतयः काश्यपाः अत्रापि दोषः स्यात्। यतोहि अयमपि तादृशः वर्तते इति अत्र शङ्का केनचित् विहिता इति भाष्यकारः प्रस्तौति। तदा उच्यते नैष दोषः लौकिकस्य तत्र गोत्रस्य ग्रहणं न चैतत् लौकिकं गोत्रम्। अर्थात् काश्यप प्रतिकृतयः काश्यपः इत्यत्र यद्यपि कश्यप शब्दः गोत्रवाची वर्तते किन्तु अत्र लौकिकं गोत्र लौकिकस्य तत्र गोत्रस्य ग्रहणं न चैतत् लौकिकं गोत्रम्। अर्थात् काश्यप प्रतिकृतयः काश्यप इत्यत्र लौकिकस्य गोत्रस्य यस्य गोत्रस्य इति विषये तत्र विचारः भवति। एतस्य जनस्य अयं गोत्रः एतस्य जनस्य गोत्रः एतद् विषये तत्र तादृशं स्वरूपं तत्र वर्तते। अत्र तु पारिभाषिकः गोत्रशब्दः गृहीतः भवति, पौत्रप्रभृति गोत्रम्। एवं रूपेण तत्र गोत्रशब्दः अत्र पारिभाषिकः गृहीतः वर्तते। अतः उच्यते न चैतत् लौकिकं गोत्रम्। यद अयन्तं यद् बहुषु ययन्तं यद् बहुषु इत्येवम् उच्यते। विदानाम् अपत्यं माणवकः वैदः वैदौ अत्रापि प्राप्नोति। यदा यद् अयन्तं यद् बहुषु ययन्तं यद् बहुषु यदा उच्यते विदानाम् अपत्यं माणवकः वैदः वैदौ अत्रापि प्राप्नोति। अतः यतोहि विदानां यत् अपत्यम् अत्र बहुत्वविवक्षामत्र वर्तते। उच्यते अलुगत्र लुकं बाधिष्यते। यद्यपि प्राप्नोति
किन्तु तस्य यदा एकवचनान्त विषय भवति द्विवचनान्त भवति वैदः वैदौ इत्यत्र तत्र गोत्रे लघुचि ये सूत्रेण तस्य अलुक् भविष्यति। अत्र अलुकम् अत्र अलुगत्र लुकं बाधिष्यते। अलुक् च कृते पुनः लुकः निमित्तं नास्ति कृत्वा पुनः लुक् न भविष्यति। एवं रूपेण भाष्यकारः अत्र प्रतिपादितवान्। अग्रे तावत् अपरं वार्तिकं वर्तते। हाँ, एकः विचारः अत्रापि तत्र वर्तते यत् अत्र काश्यपशब्दः यः वर्तते सः तत्र यद्यपि अयप्रत्ययान्तः अस्ति प्रतिकृतिविषये, प्रतिकृति बहुत्वे वर्तते, अपत्यस्य बहुत्वेन वर्तते। यदा पूर्वम् उक्तम् अत्र अपत्यप्रभृति गोत्रम् इत्यत्र तादृशः पारिभाषिकः गोत्रशब्दः अत्र गृहीतः वर्तते। सामान्यः गोत्रशब्दः तत्र तादृशः नास्ति। एवं रूपेण अत्र प्रतिपादितमस्ति। उक्तं वा अर्थात् अत्र तादृशः विचारः पूर्वमेव कृतः वर्तते। किं वर्तते? अपत्यं वा गोत्रम्, अपत्यं प्रभृति गोत्रम् इति सूत्रेण अत्र गोत्रशब्दः प्रतिपादितः। अपत्यं वा गोत्रम् परम प्रकृतेश्चापत्यः। अत्र अपत्यः कः? परम प्रकृतिः प्रकृतेश्चापत्यः। आपत्यात् जीववंशात् स्वार्थे द्वितीयः युवसंज्ञः। आपत्यात् जीववंशात्, जीवति वंशे तु युवा इति सूत्रमस्ति। आपत्यात् जीववंशात् स्वार्थे द्वितीयः युवसंज्ञः भवति। अर्थात् अत्र अपत्यत्रयम्, अनन्तरापत्यं, गोत्रापत्यं, युवापत्यं। अनन्तरापत्यं तत्र पुत्रः भवति, गोत्रापत्यं तत्र पौत्रः भवति, प्रपौत्रः भवति। किन्तु यदा प्रपितामहः जीवितः वर्तते, पितामहोऽपि जीवितः वर्तते, पितापि जीवितः वर्तते, एतस्मिन् विषये तत्र यः प्रपितामहस्य प्रपौत्रः यः वर्तते, प्रपितामहस्य तत्र युवापत्यं कथ्यते। साक्षात् यः पुत्रः सः अपत्यम् अर्थात अनंतरापत्यम, यह पौत्रः सह गोत्रापत्यम, यह प्रपौत्रः तत्रापि प्रपितामहः जीवितः वर्तते तदा, अर्थात चत्वारः अपि वंशाः तत्र जीविताः सन्ति इति विषये तत्र प्रपितामहस्य प्रपौत्रः तत्र युवापत्यं भवति। किन्तु अत्र प्रपितामहः जीवितः नास्ति, वंशत्रयमेव जीवितं वर्तते, तर्हि तस्यावस्थायां प्रपौत्रः अपि गोत्रापत्यं कथ्यते इति तात्पर्यमस्ति। अतएव अत्र उक्तम् अस्ति आपत्यात् जीववंशात् स्वार्थे द्वितीयः युवसंज्ञः स च स्त्रियाम् एकः गोत्रग्रहणम् अनर्थक्यम् च, स च स्त्रियाम् इति विषये भवति। एवं तत्र एकः गोत्रग्रहणानर्थक्यं च, एकत्र एकः गोत्रग्रहणम् अनर्थक्यं च बहुवचन लोपिषु च सिद्धम् इति एतानि वार्तिकानि पूर्वं कथितानि सन्ति, तेषामेव स्मरणम् अत्र विहितमस्ति। तत्र विदानाम् अपत्यं माणवकः इति विगृह्य विदशब्दात् द्वयोगोत्पत्तिर्भविष्यति वैदः वैदौ, अर्थात यदा विदानाम् अपत्यं माणवकः इति एव रूपेण विग्रहः क्रियते
तदा विद शब्दात् एकत्व विवक्षायां द्वित्व विवक्षायां तत्र वैदः इति वैदी इति भवति। बहुत्व विवक्षायां वैदः वेदा तत्र विदाः इति भवति। एवं तत्र वर्तते। विदस्य अपत्यं माणवकः इति विग्रह यदा क्रियते तर्हि विद शब्दात् बहुत्व विवक्षायामपि विदाः इत्येव भविष्यति अविरविकन्यायेन एवं रूपेण अत्र तथा कथितं वर्तते। विधान अत्र गोत्रस्य बहुषु लोपिनः इति वार्तिक प्रयोजनम् अन्यथा साधयति। यत्र परम प्रकृतेरेव यूनि प्रत्ययः यथा पूर्वं वर्तते आपत्यात् जीववंशात् तत्र स्वार्थिकः द्वितीय हणे क्षत्रियः से इति सूत्रेण अत्र भवति। अविरविक न्याय इत्यस्य किं तात्पर्यं? केचिदाहुः अग्रन्थोऽयं परम प्रकृतेश्चापत्य इति वाचनिकात् अस्यार्थस्य अन्ये तु वचनस्यैव अविक न्याय मूलत्वात् प्रतिपादनाय एतदुक्तम् इत्याहुः। एवं रूपेण तत्र कैयटस्य कथनं वर्तते। अत्र कैयटः यदुक्तवान् एतस्मिन् विषये यत् अन्ये तु इत्यादिना केचित् इत्यादि केचित् तु अग्रन्थो अर्थात् अयं ग्रन्थः नास्ति इति कस्यचित् कथनं वर्तते। परं प्रकृतेश्चापत्तिः इति वचनत्वात् अस्यार्थस्य अनेऽर्थे तैनैव तत्र अर्थः स्यात्। अन्ये कथयन्ति अन्ये तु वचनस्य अविवेकन्याय मूलत्वप्रतिपादनाय एतत् कथितं वर्तते इत्थम् अत्र विचारितम् अस्ति। यद्यपि एतस्य किमपि तादृशं प्रयोजनं न दृश्यते रूपेण एतत् सूत्रस्य व्याख्यानं सम्पद्यते। अग्रे तावत् सूत्रं वर्तते यूनिलुक्। यूनिलुक् इति सूत्रविषये पूर्वं काशिका दृष्ट्या विचारः क्रियते। यूनिलुक् इति सूत्रस्य विषयेपि भूयान् विचारः वर्तते। अत्र काशिकाकारोऽपि तत्र सम्यक् विचारयति। सः कथयति प्राग्दिव्यतः इति वर्तते। अर्थात् प्राग्दिव्यतः इति अंशस्य अत्रापि अनुवृत्तिर्भवति। एवं पूर्वसूत्रं यद् वर्तते गोत्रे लुगच् तस्मादपि अच् इत्यस्य अनुवृत्तिरत्र जायते। तर्हि अर्थः का भवति? प्राग्दिव्यतीये अजादौ प्रत्यये विवक्षिते बुद्धिस्थे अनुत्पन्ने एव यु प्रत्ययस्य लुक् भवति। अत्र प्राग्दिव्यतीये अर्थे अजादौ प्रत्यये विवक्षिते यदा अजादि प्रत्ययः विवक्षितः भवति कुत्र विवक्षितः भवति? बुद्धिस्थः विवक्षितः भवति। विवक्षिते बुद्धिस्थे अनुत्पन्ने एव अर्थात तसः प्रत्ययः तत्र विहितः नास्ति। तस्याम् अवस्थायां तस्य यु प्रत्ययस्य लुक् भवति। इत्थं कथम् उच्यते? यतोहि अनेन सूच्यते शब्दाः नित्याः। ये शब्दाः नित्याः सन्ति तत्र तेषां तत्र पूर्वं विधानम् अनन्तरं लुक् विधानम् एतत् उचितं नास्ति। लुक् भवति इत्यस्य तत्र अनुत्पत्तिर्भवति इत्येव कल्प्यते इति न्यायः। अयं सिद्धान्तोऽपि वर्तते वैयाकरणानाम् इति कृत्वा अत्र तमेव सिद्धान्तम् अत्र प्रस्तौति काशिकाकारः। सः कथयति प्राग्दिव्यतीये अजादौ प्रत्यये विवक्षिते बुद्धिस्थे विवक्षिते अनुत्पन्ने तस्य तस्मात् शब्दात् तत्र तस्य प्रत्ययस्य विधानं न भवति। तस्मिन् अर्थे विवक्षितम् एव सः विवक्षितः एव सः प्रत्ययः भवति। उत्पन्नः न भवति। उत्पन्नः अर्थात् विहितः न भवति। तस्याम् अवस्थायां यु प्रत्ययस्य लुक् भवति। यु प्रत्ययस्य लुक् भवति अर्थात् अविधानं भवति। तस्य लुक् भवति इत्यस्य अदर्शनं भवति। यद्यपि तत्र एव रूपेण तस्मिन् निवृत्ते सति यो यतः प्राप्नोति स तत्त्वं भवति। तो तस्मिन् निवृत्ते अर्थात् तस्य प्रत्ययस्य तत्र निवृत्ते सति यो यतः प्राप्नोति यः प्रत्ययः यतः तस्मात् यस्मात् प्राप्नोति स ततो भवति अर्थात् तत्प्रवर्तते। यथा अत्र
प्रयोगोपि दत्तः वर्तते। फाल्टा हृत इति कश्चन विद्यते, तो फाल्टा हृतस्य अपत्यं फाल्टा हृति, अतः एत सूत्रेण अत्र इय प्रत्ययः भवति। तस्यापत्यं युवा इति सूत्रं वर्तते। तो फाल्टा हृति मिमताभ्यां णफियौ इति वर्तते। अनन्तरं फाल्टा हृतः तस्य छात्रः इति विवक्षिते अर्थे बुद्धिस्थे अत्र यु प्रत्ययः यः वर्तते यश्च अत्र फाल्टा हृति मिमताभ्यां णफियौ इति सूत्रेण ण प्रत्ययः यु प्रत्ययः अत्र विवक्षितः वर्तते। तत्र बुद्धिस्थे यु प्रत्यय विवक्षिते अर्थे यु प्रत्ययस्य फाल्टा हृतस्य छात्राः इति प्रत्यय विषये अत्र किं भवति, यः युव प्रत्ययः ण प्रत्ययः तस्य लुग् भवति। तस्मिन् निवृत्ते इयन्तं यत् प्रकृति रूपं तदेव दृश्यते, तस्मात् इयश्च इत्यण भवति फाल्टा हृताः। अण प्रत्यय अर्थात छत्रादिभ्यो छात्राः इति विषये तत्र तच्छात्राः इति विषये अत्र अण प्रत्ययः भवति इयश्च इति सूत्रेण। एवं भागवित्तस्य अपत्यं भागवित्ति तस्यापत्यं युवा वृद्धा ठक् सौवीरेषु बहुलम् इति ठक् अत्र भागवित्तिकः भवति। तस्य छात्राः अत्रापि पूर्वद यु प्रत्यय निवृत्ते इयस्य सूत्रेण अत्र अण प्रत्ययः भवति, भागवित्तः इति भवति। एवं तिकस्य अपत्यं तिकतिका तिभ्यः फिय इति तैकायनिः तस्यापत्यं युवा अत्र फेश् छ च इति छ प्रत्ययः भवति। तेन तैकानीयः इति भवति युवापत्य विषये। पुनः तत्र तैकानीयस्य छात्राः इति विग्रहे यु प्रत्ययस्य तत्र निवृत्तिर्भवति। एवं वृद्धाच्छः इति छ प्रत्ययः तैकानीयः इति भवति। एवं कपिञ्जलात् कपिञ्जलस्य अपत्यं कापिञ्जलादिः भवति, नहीं कपिञ्जलादस्य अपत्यं कपिञ्जलाद इति शब्दः कश्चन वर्तते। तो कपिञ्जलादस्य अपत्यं कापिञ्जलादि अत्र इय प्रत्ययः तस्यापत्यं युवा इति विग्रहे पूर्वादिभ्यो ण्यः इति तत्र ण्यः प्रत्ययः भवति। तेन कापिञ्जलाद्यः इति सिद्ध्यति। तो कापिञ्जलाद्यस्य छात्राः इति विग्रहे अत्र ण्यः इति प्रत्ययस्य लुग् भवति। अनेन यूनि लुग् इति सूत्रेण ण्ये निवृत्ते इञश्च इति अण इति प्रत्यय कृते सति कापिञ्जलादः जायते। तो एवं रूपेण एतानि उदाहरणानि यत्र दत्तानि सन्ति। ग्लुचुकस्य अपत्यम् अत्रापि प्राचाम् अवृद्धात् फिन् बहुलम् इति सूत्रेण फिन् प्रत्यय कृते सति ग्लुचुकायनिः इति रूपं भवति। तस्यापत्यं युवा प्राग दिव्यतो अण इति सूत्रेण अण प्रत्यय कृते से ग्लौचुकायनः इति भवति। ग्लौचुकायनस्य छात्राः इति विषये तत्र यु प्रत्ययस्य अत्र ल्यूनि लुक् इति सूत्रेण लुक् भवति। अजादि अण प्रत्यय परे तेन ग्लौचुकायनः इति रूपं जायते। तो एवं रूपेण एतस्य पूरः सम्पूर्णः विचारः अत्र कृतः वर्तते। अनेकानि उदाहरणानि यत्र दत्तानि सन्ति। अचि इति कथम्, अर्थात अजादि प्रत्यय परे एव लुक् प्रत्यय तत्र युवा प्रत्ययस्य लुक् भवति। यदा फाल्टा हृत रूप्यं फाल्टा हृतमयम् अत्र तु न भवति, यतो यत्र रूप प्रत्ययः मयट् प्रत्ययः अजादि प्रत्ययः न प्राग्दिव्यतीये विषये भवति। तेन भागवित्तिकाय हितं भागवित्तकीयम् इत्यत्र यः हितार्थः स प्राग्दिव्यती विषये नास्ति, अनन्तरं वर्तते स्मात् हेतोः अत्र एतस्य सूत्रस्य प्रवृत्तिर्न भवति। एवम् अग्रे तत्र एवं भूतः विचारः यद्यपि अत्र काशिकाग्रन्थे सञ्जातः वर्तते। अधुना वयं तत्र भाष्यदृष्ट्या
विचारं कुर्मः भाष्यकारः यूनि लुक् इति सूत्रविषये किं विचारयति, कीदृशं विचारं विदधाति तद् अत्र उच्यते। यूनि लुग् अच् इति चेत् प्रत्ययस्य यथेष्ट प्रसंगः। अत्र युवापत्य विषये विहितः यः प्रत्ययः तस्य अजादौ प्रत्यये परे लुक् भवति इति यत् सूत्रस्य अर्थः अत्र कृतः वर्तते। योनि लुग् अचिति चेत् प्रत्ययस्य अयथेष्टं प्राप्नोति, प्रत्ययस्य अयथेष्टं स्वरूपं प्राप्नोति, यथेष्टं स्वरूपं न प्राप्नोति। अनिष्टे प्रत्यय अवस्थिते लुक् अर्थात अनिष्टे प्रत्यय अवस्थिते लुक् स्यात्। अनिष्टस्य प्रत्ययस्य श्रवणं प्रसज्येत अर्थात अनिष्टे प्रत्यये अवस्थिते लुक् स्यात्। अनिष्टस्य प्रत्ययस्य तत्र श्रवणं प्रसज्येत इति अत्र दोषः कश्चन दत्तः वर्तते एतस्मिन् विषये। तत्र भाष्यकारः तस्मिन् विषये किं समादधाति इति विषये तत्र वार्तिकम् उपन्यस्तमस्ति। सिद्धं तो विशेषेण लुग् वचनं हलि च प्रतिषेधः अर्थात सिद्धमेत। कथं सिद्धमस्ति? अविशेषेण लुकम् उक्त्वा हलि न इति वक्ष्यामि। अविशेषेण लुकम् उक्त्वा, विशेषेण अर्थात सामान्येन तत्र युवा प्रत्ययस्य लुक् भवति अजादौ प्रत्यये परे। अजादौ प्रत्यये परे इत्युक्ते तत्र हलि परे लोपः न भवति इत्यर्थः इति सिद्ध्यति। किन्तु यदा गोत्रे यूनि लुग् हल् न हलि इति सूत्रं यदा क्रियते तदा तु अत्र सूत्रभेदः प्रसज्येत। सूत्रं तर्हि विद्यते। उच्यते यथा न्यासमेव अस्ति। यूनि लुगच् इत्येव सूत्रं भवति। यूनि लुक् इति सूत्रं यूनि लुक् वर्तते, अच् इत्यस्य अनुवृत्तिर्भवति। ननु चोक्तं यूनि लुगच् इति चेत् प्रत्ययस्य अयथेष्ट प्रसंगः इति भवान् वदति। तस्य समाधानं कथं स्यात्? उच्यते नैष दोषः अर्थात अचीति नैषा परसप्तमी। अत्र अचि यत् विद्यते तत्र पूर्वं यत् सूत्रम् आगतमस्ति गोत्रे लुगच् इति तथा अच् इति अत्र अनुवर्तते। तत्र अच् इत्यत्र का सप्तमी अर्थात सत्सप्तमी वर्तते, औपश्लेषिकी सप्तमी वर्तते। कथं भूता सप्तमी अत्र वर्तते इति प्रश्नः। उच्यते अच् इति नैषा परसप्तमी, एषा परसप्तमी नास्ति। का तर्हि विषय सप्तमी वर्तते अर्थात अजादि प्रत्यय विषये एवं रूपेण तत्र तस्य अजादि विषये अजादौ विषये इति उक्तम्। तो तत्र अचि विषये लुकि कृत्ये यः प्रत्ययः प्राप्नोति स ततः भविष्यति इति तात्पर्य। अर्थात तत्र विषय सप्तमी वर्तते। अर्थात युवा प्रत्ययस्य लुक भवति अजादि विषये, अजादि प्रत्यय विषये। तत्र अच विषये लुकि कृते यः प्रत्ययः अत्र प्राप्नोति स प्रत्ययः तत्र भवति इत्यर्थः। तस्य तत्र आवश्यक तत्र कश्चन दोषः नास्ति। प्रश्नः भवति इत्थं स्वीकारे एतस्य सूत्रस्य कानि कानि प्रयोजनानि भवितुम् अर्हन्ति, कानि पुनः अस्य योगस्य प्रयोजनानि। अधुना प्रयोजन विषये अनेकानि वार्तिकानि अत्र उपस्थापितानि, तेषां क्रमशः विवेचनं क्रियते। यदा यद्यपि काशिकाकारेणापि तत्र एते प्रयोगाः तत्र प्रदर्शिताः सन्ति, किन्तु तान्यपि भाष्यानुसारमेव प्रदर्शितानि सन्ति इति कृत्वा भाष्यकारेण यादृशः विचारः कृतः वर्तते स विचारः सम्यक्तया अत्र उपस्थापनीयः। प्रयोजनं सौवीरगोत्रेभ्यो णठच्छाः इति प्रथमं वार्तिकं प्रयोजन विषय वर्तते। प्रयोजनं सौवीरगोत्रेभ्यः णठच्छाः
एवं तत्र ण विषये फाटा हृते अपत्यम माणवकः फाटा हृत अत्र ण प्रत्यय पूर्वं भवति। अनन्तरं फाटा हृतस्य यूनः अर्थात् युवापत्यम् इति विषये अत्र ठक् प्रत्ययः भवति। तेन फाटा हृतिकः इति भवति। अनन्तरं तत्र फाटा हृतिकस्य छात्राः यदा एवं विग्रहः क्रियते छ प्रत्ययः क्रियते तदा अत्र युवा तत्र युव प्रत्ययस्य तत्र लुक् भवति। योनि लुक् इति सूत्रेण तेन फाटा हृतः इति एव तत्र अण प्रत्यान्त तत्र सिद्ध्यति। एवमेव ठक् विषये ण ठक् छ इति तेषां तत्र कथं तत्र ण प्रत्यय विषये अर्थात् फाटा हृतिः पूर्व एवं तत्र ज्ञातव्यमस्ति। पूर्वं फाटा हृतस्य अपत्यं फाटा हृतिः इति भवति। पुनः फाटा हृतेः अपत्यम् इति विषये अत्र प्रत्ययः भवति। तदनन्तरं फाटा हृतस्य यूनः इति विग्रहे यः प्रत्ययः विहितः भवति तस्य फाटा हृतस्य छात्रः इति विषये तत्र तस्य लोपः भवति यथा पूर्वम् अत्र विचारितम् आसीत्। अर्थात् अत्र अत इय इति सूत्रेण अत्र इय प्रत्ययः तत्र गोत्रापत्र विषये पुनः फाटा हृति मिमिताभ्यां च इति सूत्रेण ण प्रत्ययः पुनः तस्य छात्रः इति विषये अत्र इयश्च इति सूत्रेण अण प्रत्ययस्य विचारः भवति। एवं अत्र अण प्रत्ययस्य लुक् भवति यः युवापत्यार्थे अत्र विहितः वर्तते। एवं भागवित्तेः अपत्यं माणवकः भागवित्तिकः भागवित्तिकस्य यूनः छात्रः भागवित्तः अत्र ठक् प्रत्ययस्य विषये। तो भागवित्त इत्यस्मात् पूर्वम् इञ प्रत्ययः अनन्तरं तत्र अत इञ सूत्रेण पुनः तत्र युवा प्रत्ययः अत्र ठक् प्रत्ययः भवति। फाटा हृतस्य भागवित्तस्य भागवित्तिकस्य यूनः इति विषये अत्र ठक् वृद्धा ठक् सौवीरेषु बहुलम् इति सूत्रेण अत्र ठक् प्रत्ययः भवति। पुनः यदा तत्र भागवित्तिकस्य छात्राः इति यदा विग्रहः भवति तदा यूनि प्रत्ययः यः तत्र ठक् प्रत्ययः तस्य अनेन सूत्रेण लुक् भवति। एवं छ प्रत्यय विषये अत्र तिकायन इति शब्दः भवति। तिकायनिः इति पूर्वं तत्र तिकायनस्य गोत्रापत्यं तैकायनि अत्र अतैः सूत्रेण इञ प्रत्ययः। अनन्तरं तत्र एवं तत्र तिकस्य अपत्यं क्षम्यतामत्र तिकस्य अपत्यम् इति विषये तिकातिभ्यः फि इति सूत्रेण प्रिय प्रत्ययः भवति गोत्रापत्य विषये। अनन्तरं तत्र तैकायनेः युवापत्यम् इति विग्रहे अत्र फेष् छ च इति सूत्रेण छ प्रत्ययः भवति। तदा यदा पुनः तैकायनीयस्य छात्रः इति विग्रहः यदा क्रियते तदा तस्मिन् विषये अत्र वृद्धाच्छः इति क्षम्यतां तेन अत्र तस्मिन् प्रत्यय विधाने अत्र छ प्रत्ययस्य लुक् भवति एवं रूपेण अत्र विचारः सञ्जातः। अत्र छ प्रत्ययस्य लुक् कथं भवति केन रूपेण भवति इति विषये अत्र ज्ञातव्यम् अस्ति। युवाप्रत्ययवृद्धाच्छ इति सूत्रेण अत्र छ प्रत्ययतैकारि इत्यत्र प्राप्यते तस्य लुक् भवति इत्यर्थः। एवं रूपेण अत्र विचारः सञ्जातः। अग्रे तावत् वार्तिकं वर्तते प्रयोजनवार्तिकम् ईयण्यो सर्वत्र
इयण्यौ सर्वत्र प्रयोजनम् यथा उपगोरपत्यम औपगवः औपगवस्य गोत्रापत्यम औपगविः औपगवेः यूनः औपगवेः छात्राः इति विग्रहे अत्रापि तत्र युवापत्ये यः प्रत्ययः इय प्रत्ययः विहितः तस्य लुक् भवति अत्र च वृद्धाच्छ इत्यनेन अत्र छ प्रत्ययः भवति एवं अत्र विचारः वर्तते। अत्र भाष्यकारः कहते थे इयण्यौ सर्वत्र प्रयोजनौ उपगवेर्यूनः छात्राः औपगवीयाः तो वृद्धवत् अतिदेशे सति इयः गोत्रे इत्यण प्राप्नोति इय प्रत्ययान्तात् अत्र इयश्च इति सूत्रेण अत्र अण् प्रत्ययः प्राप्नोति। भवान् कथयति अत्र तस्य लोपः भवति इति विषये उच्यते नैष दोषः प्रत्याख्यायते असौ अतिदेशः अर्थात् वृद्धवत् देशे सति इयश्च इति सूत्रेण अत्र गोत्रे अण् प्राप्नोति इति यत् कथनं वर्तते तत्र उच्यते वृद्धवत् यः अतिदेशः स तस्य प्रत्याख्यानं क्रियते। कथं यानि प्रयोजनानि तानि ज्ञापकेन सिद्धानि कथं यानि प्रयोजनानि इति प्रश्नः तेषां तत्र यानि प्रयोजनानि तेषां सिद्धिः कथं स्यात् उच्यते तानि ज्ञापकेन सिद्धानि तेषां सिद्धिः ज्ञापकेन स्यात् इति अत्र भाष्यकारः प्रतिपादयति। अत्र ज्ञापकेन स्यात् इत्यस्य किं तात्पर्यम् अत्र एतद् विषये प्रतिपादयति तत्र प्रदीपकारः स कथयति राजान्याद् भूय मनुष्याच्च इति वक्ष्यमाणेन अत्र ज्ञापकेन तदेदम् इयः लुका विना पि औपगवीया इति छस्य सिद्धत्वात् अनुदाहरणमेतत् इति तत्र काशिका प्रदीपकारेण प्रतिपादितम्। अत्र लुका बिना इत्यस्य इयश्च इत्यस्य तु तेन न ज्ञापकेन प्राप्तिः तत्र शास्त्रीय गोत्रस्यैव ग्रहणात् इति वक्ष्यते एव रूपेण तत्र अर्थात् यस् इति सूत्रेण यत् गोत्र अपत्यार्थे भवति गोत्रापत्यार्थे तत्र अत्रापि तत्र शास्त्रीय अर्थात् पारिभाषिकः एव तत्र गोत्रः अत्र गृहीतः भवति। अग्रे तत्र प्रयोजन विषय उच्यते यत् ख छान्तात् तर्हि इयः प्रयोजनम् यत् प्रत्ययान्तात् ख प्रत्ययान्तात् छ प्रत्ययान्तात् अत्र इयः प्रयोजनं भवति। यत् इति प्रत्यय विषये श्वशुरस्य अपत्यं श्वशुर्यः अत्र यत् प्रत्ययः वर्तते। अत्र अनन्तरं तत्र यः प्रत्ययः अनन्तरं श्वशुर्यस्य अपत्यम् अर्थात् गोत्रापत्यं श्वाशुरिः इति भवति। श्वाशुरेः युवापत्यम् अत्र यदा उच्यते तर्हि अत्र तत्र किं भवति अत्र य प्रत्ययस्य लोपः भवति। अनन्तरं तत्र श्वाशुरेः छात्राः इति विषये अत्र पुनः इयश्च इति सूत्रेण अण् प्रत्यये कृते श्वासुरा इति भवति। एवं ख प्रत्ययस्य अत्र कुलस्य अपत्यं कुलीनः कुलीनस्य अपत्यं कौलीनिः एवं कौलीनेः युवापत्यम् इति विषये अत्र ख प्रत्ययस्य लुक् भवति। अनन्तरं तत्र छात्राः इति विषये यः अण् प्रत्ययः वर्तते तेन कौलीनाः इति रूपं सिद्ध्यति। अत्र ख प्रत्ययः कुलशब्दात् कुलात् खः इति सूत्रेण अत्र भवति। एवं श्वशुर शब्दः श्वशुरस्य अपत्यं स्वश्रियः श्वशुश्छ इति सूत्रेण अत्र छ प्रत्ययः भवति। स्वश्रियस्य युवापत्यम् इति विषये अत्र अत इ सूत्रेण इय प्रत्ययः भवति।
अनन्तरम् अत्र किं भवति छ प्रत्ययस्य लुक् भवति तेन अनन्तरम् अपि यूनः तत्र स्वश्रिये छात्राः इति विग्रहे अत्रापि तत्र वृद्धाच्छा स्त्रीने छ प्रत्यय कृते स्वाश्रियाः इति रूपं जायते एवं रूपेण एतस्यापि विचारः अत्र जातः अर्थात एतदपि प्रयोजनम् एतान्यपि प्रयोजनानि कथितानि सन्ति अत्र प्रयोजन विषये कश्चन भिन्नः विचारः आयाति एतान्यपि हि न सन्ति प्रयोजनानि अर्थात यानि प्रयोजनानि साम्प्रतम् उपस्थापितानि सन्ति तानि प्रयोजनानि न भवितुमर्हन्ति अत्रापि यूनि श्वशुर्यः कुलीनः स्वश्रियः इत्येव भवितव्यम् कथं भवितव्यम् यतो हि अत्र यूनि अपि श्वशुर्यः इति कथं स्यात् यतो हि तत्र यत् प्रत्ययः कुलीनः इति ख प्रत्ययस्य लोपः स्वश्रियः इति तत्र छ प्रत्ययस्य लोपः स्यात् तर्हि कथम् एते तादृशाः भवेयुः उच्यते उक्तमेतत् अणियोर्लुकि अब्राह्मण गोत्र मात्राद् युव प्रत्ययस्योपसंख्यानम् इति पूर्वं कथितं वर्तते अर्थात अणि विषये अणिलुक विषये इण प्रत्यय विषये अब्राह्मण गोत्र मात्राद् युव प्रत्ययस्य उपसंख्यानम् अर्थात ब्राह्मणवाची यह शब्दः वर्तते गोत्रवाची यह शब्दः वर्तते एवं तत्र अब्राह्मण गोत्र मात्रादि युव प्रत्ययस्य मात्रादि युव प्रत्ययस्य उपसंख्यानम् तात्पर्यं किमस्ति श्वशुरस्य पत्यम् इत्यस्य श्वशुरात् यत् इति यत् प्रत्यये ततः पत्यार्थे अत इय् प्रत्ययः यूनि लुक् इत्यनेन लुकि प्राग्दिवतरि इत्यणि च श्वासुरः इति सिद्ध्यति इति तत्पूर्वम् उक्तमस्ति नक्षत्रेस्तु यून् लुगणीणौ इति सूत्रे एतद् वार्तिकम् अत्र कथितमस्ति यद् वार्तिकम् अणियोर् अब्राह्मण गोत्र इत्यादि यद् उपस्थाप्यते तत्र नक्षत्रियार्षयितो यूनि लुग अणियौ एवं रूपेण एतद् वार्तिकम् अस्ति तस्मिन् विषये एतत् उच्यते अत्र अयं विचारः अत्र समागतः वर्तते तत्र एतद् विषयेपि विचारः प्रधानतया करणीयः वर्तते यत् तत्र एवम् अस्ति तत्र अणियोर नार्षयोर गुरुपोत्तमः शं गोत्रे इति सूत्रं वर्तते गोत्रे यौ अण् इति इति प्रत्ययौ विहितौ कथं भूतौ तत्र अनार्षौ अर्थात ऋषि विषय न तत्र स्याताम् तत्र अण् प्रत्ययान्तस्य अथ च इय प्रत्ययान्तस्य प्रातिपदिकस्य गुरुपोत्तम स्त्रियां शङ्गादेशो भवति इति अत्र सूत्रम् एतद् वर्तते यस्य विषये तत्र पूर्वं चर्चा कृता अस्ति तत्रैव अत्र एतस्मिन् सूत्र विषये तत्र अपरमपि किञ्चित् वार्तिकं तत्र उपन्यस्तम् अस्ति यस्य विषये अत्र तादृशः विचारः अत्र कृतः वर्तते तद् वार्तिकम् अस्ति किल तत्र
तत्र वार्तिकम् आगतमस्ति यस्य विषये अत्र भाष्यकारेण अत्र कथितमस्ति यत् अत्र अणियोरस अब्राह्मण गोत्र मात्राद् यु प्रत्यस्योपसंख्यानम् इत्युक्तं वर्तते। अब्राह्मण गोत्रात् यु प्रत्यस्य संख्यानम् अर्थात ब्राह्मण अब्राह्मण गोत्र, तो गोत्र विषय यत्र वर्तते ब्राह्मण विषय यत्र वर्तते तद्भिन्नस्यैव अत्र विचारः भवति, अन्यस्य विचारः न भवति इति अनेन प्रतिपादितमस्ति। अतएव अत्र उक्तं भाष्यकारेण अणियोः लुकि अब्राह्मण गोत्र मात्राद् यु प्रत्यस्य उपसंख्यानम् इत्युक्तम् अस्ति। एतस्य व्याख्यानमपि अग्रे कथयति। अब्राह्मण गोत्र मात्रात् इत्युक्ते न चैतत् अब्राह्मण गोत्र मात्रम्। अत्र श्वशुर्यः कुलीनः स्वश्रियः इति एते शब्दाः ये कथिताः वर्तन्ते ते ब्राह्मण गोत्र मात्रात् न सन्ति। न चैतत् अब्राह्मण गोत्र मात्रम् अर्थात अब्राह्मण गोत्र मात्रम् ब्राह्मण विषये भी वर्तते गोत्र विषये वर्तते। अब्राह्मण गोत्र मात्रात् इति नायं पर्युदाशः यदन्यद् अब्राह्मण गोत्र मात्रात् इत्युच्यते ब्राह्मण गोत्र मात्र इत्युच्यते। अर्थात अत्र अब्राह्मण गोत्र मात्रात् इत्यत्र पर्युदासः नास्ति। तो हि पर्युदासः स्यात् तर्हि ब्राह्मण भिन्नः ब्राह्मण सदृशः गोत्र भिन्नः गोत्र सदृशः मात्रा भिन्नः मात्रा सदृशः एवं रूपेण तत्स्वरूपं नास्ति। अब्राह्मण गोत्र मात्रा इति नायं पर्युदासः यदन्यद् ब्राह्मण गोत्र मात्रात् स्यात् किं तर्हि प्रसज्य प्रतिषेधः अर्थात ब्राह्मण गोत्र मात्रा न इति तत्र विचारः भवति। प्रसज्य प्रतिषेधः वर्तते अर्थात् तस्य निषेधः भवति। अर्थात यु प्रत्यय मात्रस्य लुकं विधाय ब्राह्मण गोत्रात् परस्य स निषिध्यते। यु प्रत्यय मात्रस्य लोपः तु भवति लुक् भवति किन्तु ब्राह्मणवाची शब्दः यः वर्तते गोत्रवाची शब्दः तस्मात् परः या यु प्रत्ययः तस्य लुक् न भवति इत्यस्य तात्पर्यम्। एतत् तु स्वीकरणीयमेव इति भाष्यकारः कथयति। अवश्यं चैतदेवं विज्ञेयं तेन मायूरिः कापोतिः कापिञ्जलिः इति तेषां शब्दानां सिद्धिर्भवति। अत्र मयूरस्य पक्षविशेषस्य गोत्रे इय तदन्तान्यून्ययश् इति फक् भवति तस्य लुक् क्रियते एवं रूपेण अत्र विचारः जातः। अग्रे एतद्विषये भूयान् विचारः वर्तते यस्मिन् विषये अग्रे वयं तत्र विचारं कुर्मः। तत्र समयस्य आधिक्यात् तत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।